देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुतं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुतं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभे सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनीधीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः।
देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभै सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिने धीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि शुभै सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनी धीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। देवन्दिराणि नमोस्तुभ्यं देवन्दिरा प्रियभामिनी विवाहभाग्यम् आरोग्यं पुत्रलाभं से धीमहि भातिं देहि सुदं देहि सौभाग्यं धीमहि शुभै सौमाङ्गल्यं शुभं ज्ञानं धीमहि गर्भरक्षाम्बिके कात्यायिनी महामाये महायोगिनी धीश्वरी नन्दगोपासुदं देवं भातिं मे गुरुदे नमः। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्। गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि
तन्नो देवी प्रचोदयात्। ॐ गर्भरक्षाम्बिकायै च विद्महे मङ्गलादेवतायै च धीमहि तन्नो देवी प्रचोदयात्।